ॐ अस्य श्री कीलकस्तोत्र मंत्रस्य शिवर्षिः अनुष्टुप् छन्दः श्री महासरस्वती देवता श्री जगदम्बा प्रीत्यर्थं सप्तशते पाठांग जपे विनियोगः ओम नमश्चंडिकायै ओम मार्कंडेय उवाच विशुद्ध ज्ञान देहाय त्रिवेदी दिव्य चक्षुषे श्रेय प्राप्ति निमित्ताय नमः सोमार्धधारिणे सर्वमेदत् विनायस्तो मंत्राणामपि कीलकम् सोभिक्षेममवाप्नोति सततम् जाप्य तत्परः सिद्धयन्तु छाडनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां नित्यं स्तोत्रमात्रेण सिध्यति न मंत्रो नौषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिध्येत सर्वमुच्छाडनादिकं समग्राण्यपि सिध्यन्ति लोकशङ्कामिमां हरः कृत्वा निमन्त्रयामास सर्वमेवमितं शुभम् स्तोत्रं वैचण्डिकायास्तु तच्च गुह्यं चकारसः समाप्तिर्न च पुण्यस्य तां यदा वन्नयन्त्रणां सोभिक्षेममवाप्नोति सर्वमेव न संशयः कृष्णायां वा चतुर्दश्यामष्टम्यां वा समागितः दधाति प्रतिगृह्णाति नान्यत्यैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विदायैनां नित्यं जपति सुस्फुटं ससिद्धः सकणस्सोऽपि गन्धर्वो जायते वने न चैव्याप्यडतस्तस्य भयं क्वापि हि जायते नापमृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत ह्यकुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पन्नम् इदं प्रारभ्यते बुधैः सौभाग्याति च यत्किञ्चित् दृश्यते ललना जने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभम् शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्छकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पतः शत्रुहानि परो मोक्षस्तूयते सा न किं जनैः इति श्रीभगवत्याः कीलकस्तोत्रं सम्पूर्णम्।